नमस्सर्वेभ्यः पुनः। तत्र मासद्वयात् प्राक् अस्माकं राष्ट्रियसंस्कृतविश्वविद्यालय पक्षतः शिक्षाविभागस्य पक्षतश्च वयं सर्वेपि शास्त्रीशिक्षाशास्त्री पञ्चमसत्रीयविद्यार्थिनः दक्षिणभारतदेशे प्रसिद्धान् तत्र प्रदेशान् द्रष्टुम् एकां शैक्षिकां यात्रां गतवन्तः। तस्मिन् तावत् शैक्षिकयात्राकाले वयं तञ्जावूरुनगरम् इति किञ्चन विशिष्टं नगरं तत्र तमिळनाडुप्रदेशे विद्यमानं दृष्टवन्तः। सः तञ्जावूरुप्रदेशः आध्यात्मिकक्षेत्रतया, सांस्कृतिकक्षेत्रतया एवञ्च वैज्ञानिकक्षेत्रतया अपि प्रसिद्धः वर्तते। तस्मिन् तञ्जावूरुप्रदेशे आध्यात्मिकविशेषं द्योतयितुम् एवञ्च चारित्रकशिल्पसौन्दर्यञ्च द्योतयितुं बृहदीश्वरालयः इति कश्चन बृहत् शिवालयः विद्यते। सः शिवालयः किमर्थं विशिष्टः इति चेत् सः सहस्रवर्षेभ्यः पूर्वं प्रायः निर्मितः शिवालयः वर्तते चोळवंशीयैः राजभिः। एवं रूपेण तस्मिन् शिवालये तावत् बृहत् शिवलिंगं वर्तते, बृहत् आकारकम्। एवञ्च तस्य बृहत् शिवलिंगस्य उपरि पुनः महान् तत्र सर्पाभरणविग्रहः वर्तते। एवं तत् दृष्ट्वा तत् शिवलिंगं दृष्ट्वा एवञ्च तत् नाग आभरणं दृष्ट्वा अस्माकं मनसि शिवसङ्कल्पेन कश्चन श्लोकः उदितः। संवीक्ष्य ते बृहदुदारमनोज्ञरूपम्, संवीक्ष्य ते बृहदुदारमनोज्ञरूपम्, तत्तुल्यतां समभियातु महोफणीशः, तत्तुल्यतां समभियातु महोफणीशः, प्राक्कण्ठहारलघुभूषणरूप एव, प्राक्कण्ठहारलघुभूषणरूप एव, छत्री भवन् भजति हे बृहदीश्वर त्वाम् इति श्लोकः। तर्हि कः अर्थः अस्य इति चेत् वस्तुतः शिवः कैलासे तत्र आसीत्। तस्मिन् समये शिवस्य गळे यः सर्पराजः आदिशेषः आसीत् सः सामान्यः कण्ठभूषणरूपेण लघुरूपः एव आसीत्। किन्तु अधुना बृहदीश्वर आलये सः बृहदाकारकः जातः किल शिवः। अतः तस्य तेन समानतां प्राप्तुम् अयं सर्पराजः अपि बृहत् आकारकः भूत्वा तत्र शिवलिङ्गस्य उपरि छत्रत्वेन विराजते, एवञ्च शिवं सेवते इति भावनया अयं श्लोकः शिवसङ्कल्पेन उक्तः। एवञ्च तस्य बृहदीश्वरालयस्य गोपुरं यद्वर्तते तत् इतोपि बृहद्वर्तते। तद् अस्माकं प्रपञ्चे एव अतिबृहत्तमम् एवञ्च अतिप्राचीनतमं च गोपुरं वर्तते इति अस्माकं सर्वेषामपि भारतीयानां गर्वकारणं वर्तते। एवं रूपेण अस्माभिः जन्मनि कदापि एकवारं वा तञ्जावूरुनगरं द्रष्टव्यम् इत्युक्त्वा विरमामि। नमः शिवाय।